नमो नमः। अस्माकं साप्ताहिकचर्चित विषयस्य प्रसंगे कर्मानुगो गच्छति जीव एक अस्मिन् संदर्भे तत्संबंधितं विचारं प्रस्तौमि। केवलैर्जल्पितैः एव कार्यसिद्धिर्न जायते। अनेके सन्ति ये दिवास्वप्नं पश्यन्ति, बहु वदन्ति, बहु भाषन्ते, परन्तु कार्येण किमपि न कुर्वन्ति, अलसेन समयं यापयन्ति। तेषां परिश्रमः न तु उत्साहजनकः भवति स्वकीयं लक्ष्यम् अधिगन्तुम्। एते स्वप्नं पश्यन्तः जनाः कदापि सिद्धिं न प्राप्नुवन्ति। यथा स्वप्ने कश्चित् सिद्धिं प्राप्नोति, तथैव स्वप्नवत् तेषां साफल्यं भवति। अतः कार्यात् पूर्वं तस्मिन् विषये डिण्डिम्बं वादयित्वा अत्र तत्र कथयित्वा स्वकीयस्य कार्यस्य विषये सर्वान् सूचयित्वा यः किमपि न करोति सः पश्चात् उपहासस्य विषयः भवति, परिहासस्य व्यक्तिः भवति। सर्वे तम् उपहसन्ति, सर्वे तस्य समालोचनां कुर्वन्ति। अतः बहुभाषकत्वम् एकः उत्तमः गुणः नास्ति। कार्यसिद्ध्यर्थं लक्ष्यं मनसि निधाय तत् प्राप्तुं क्रमशः कार्यं करणीयं, येन वयं लक्ष्यं प्रति शनैः शनैः गमिष्यामः। अतः बहु कथनं कार्यात् पूर्वं न तु उचितं भवति। अनेके वदन्ति ते किमपि न कुर्वन्ति, अयं न तु उत्तमः स्वभावः वर्तते। उत्तमः स्वभावः स वर्तते य स्वकार्येण अन्यान् प्रभावयति, यः कार्यं कृत्वा अन्यान् स्वकार्येण प्रभावयति यत् एवं करणीयमिति। वाचा न कथयति, कमपि न निर्दिशति, परन्तु एवं क्रियाविधिम् अनुसरति, समयसारणिम् अनुसरति। सर्वे तं दृष्ट्वा एव मौनेन तं तस्मात् बहु शिक्षन्ते। स एव आदर्शः। ये प्रगल्भाः सन्ति वृथा स्फाटनं कुर्वन्ति, गर्वं कुर्वन्ति, एवं करिष्यामि, एवं भविष्यामि, ते किमपि न भवन्ति। अतः लक्ष्यं कदापि पूर्वं न कथयित्वा कार्ये मतिं निधाय यथाशक्ति यथा बुद्धि कर्म कृत्वा योग्येभ्यः जनेभ्यः उपदेशं गृहीत्वा स्वकीयां शङ्कां दूरीकृत्य शनैः शनैः गन्तव्यं, येन वयं कर्मसु सिद्धिं प्राप्स्यामः। सिद्धो आनन्दः, सिद्धो आदरः, सम्मानः वर्धते। सर्वे प्रसन्नाः, प्रमुदिताः, पुलकिताः भवन्ति साफल्यं श्रुत्वा। वृथा जल्पनेन समयं
यापयित्वा जनानां उपहासभूमिः जनानां परिहासभूमिः न भवेयुः इति मम कथनस्य आशयः। नमो नमः।